नमस्कारः मित्राणि, मम नाम कावेरी। अहं राष्ट्रीयसंस्कृतविश्वविद्यालये शास्त्रीशिक्षाशास्त्रे तृतीयवर्षं पठन्ती अस्मि। अद्य वयम् एकं प्रसिद्धक्षेत्रस्य विषये ज्ञास्यामः। कर्नूल् जिल्लायां कोत्तपल्लिमण्डले नल्लमल्लावने मध्ये चारुकोशिरिनदीतीरे कोलण्डुभारती इत्यस्य नाम्ना प्रसिद्धक्षेत्रम् अस्ति। तत्र कोलण्डुभारती श्रीचक्रसञ्चारयन्त्रे प्रतिष्ठा अस्ति। एतत् आलयम् एकादशशताब्दे चालुक्यराजानां काले निर्मितम् अस्ति। कृतायुगे सप्तऋषयः यागं कर्तुम् आगतवन्तः। तस्मिन् समये तस्याः संरक्षणार्थं सरस्वतीदेवी एव स्वयम्भूप्रतिष्ठा अस्ति। तत्र अक्षराभ्यासं, जिह्वायां बीजाक्षराणि अपि लेखिष्यते। तत्र अन्य विशेषमपि अस्ति। तत्र सप्त शिवालयाः सन्ति। तत्र स्थिताः शिवलिङ्गाः रक्तशिलाखण्डैः निर्मितम् अस्ति। तत्र वरुणतीर्थम् इति नाम्ना एकं जलपातमपि अस्ति।